ओम नमो नारायणाय नमः शिवाय। मंत्रपुष्पम्। धाता पुरस्ताद्य मुदा जहारा शुक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था आयनाय विद्यते। ओम सहस्रशीर्षं देवं विश्वाक्ष्मं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणः परो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म तत्त्वं नारायणः परः नारायणः परो ध्याता ध्यानं नारायणः परः। यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते अपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः। अनन्तमव्ययं कविगं समुद्रे अन्तं विश्वसम्भुवम् पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं स्थिराभिस्तु लम्भत्याकोशसन्निभम् तस्यान्ते शुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्य मध्ये महानग्निर्विश्वाच्चिर्विश्वतोमुखः सोऽग्रभुग्भिर्भजन्तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमदशायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहम् आपादतलमस्तकः। तस्य मध्ये वह्निशिखा अणीयोध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्यणूपमा। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स इन्द्रः सोऽक्षरः परमस्वराट्। यो अपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्नेरायतनं वेद आयतनवान् भवति। आपो वा अग्नेरायतनम् आयतनवान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायोरायतनं वेद आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। असो वै तपन्नपामायतनम् आयतनवान् भवति। यो अमुष्य तपत आयतनं वेद आयतनवान् भवति। आपो वा अमुष्य तपत आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्या आयतनम् आयतनवान् भवति। य एवं वेद यो अपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यत्संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति। य एवं वेद यो अप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते। त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम्। ॐ राजाधिराजाय प्रहस्य साहिने नमो वयं वैश्रवणाय कुर्महे। स मे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः।
ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वम् इन्द्रगं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः। त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरोम्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो अधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवोम्। तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवि वचक्षुराततम्। तद्विप्रोऽसो विपन्यवो जागृवांसः समिन्धते विष्णोर्यतत्परमं पदम्। ऋतुगं सत्यं परं ब्रह्मा पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। आकाशात् पतितं तोयं यदा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। ॐ शान्तिः शान्तिः शान्तिः।